उमासहस्रम् अष्टमस्तवकम्। तमसामभितो हन्ता चण्डिकाहासवासरः सतां हृदयराजीवा विकासाय प्रकल्पतां। या निद्रा सर्वभूतानां योगनिद्रा रमापतेः वीर्यतां सा महाकाली महाकालसखी सखे। विरिञ्चिनास्तु ते मातः कालित्वं चेन्न मुञ्चसि मधुकैटभसंहारं करोतु कथमच्युतः। वासवः काशनीकाशयशोऽलङ्कृत दिङ्मुखः महाग्रविक्रमाद्यस्य दासीदाजोपराङ्मुखः। यत्प्रतापेन सन्तप्तो मन्ये बाडवरूपभृत् भगवाननलोऽद्यापि सिन्धुवासं न मुञ्चति। कुर्वाणे भूतकथनं यस्मिन् विस्मितचेतसः एष एवान्तको नाह मिथ्यासीदन्तकस्य धीः। रणे येनातिरस्कृत्य त्यक्तो राक्षस इत्यतः चिराय हरिदीशेषु कोणेशः प्राप्तवान् यशः। यन्नियन्तुम् अशक्यस्य कुर्वाणमसतिः क्रियाः नियन्तुरसतामासीत् पाशिनो मलिनं यशः। बाहुवीर्यपराभूतो यस्य प्रायेण मारुतः बभूव क्षणदान्तेषु रतान्तपरिचारकः। निधिं येने जितो हित्वा राजराजः पलायुतः स्पष्टं बभाणमाधुर्यं प्राणानामखिलादपि। यस्मिन् उत्तरपूर्वस्य दिश एकादशाधिपाः कण्ठा बभूवुः क्रात्मीयकण्ठोपमितकीर्तयः। निजशुद्धान्तकान्तानाम् आनवैरेव निर्जितं ललज्जेयः पुनर्जित्वा शूरमानी सुधाकरं। बालस्येव क्रीडनकैः प्रवीरैर्यस्य केलतः लीलाकन्दुकधीरासीत् देवेधीधितिमालिनी। त्रियमाचर शुद्धान्तभ्रूविलासनिवारणं विष्णोः सुदर्शनचक्रं यस्य नापश्यदन्तरम्। महिषं तं महावीर्यं या सर्वसुरदेहजा अवधिद्धानवं तस्यै चण्डिकायै नमो नमः। मुखं तवासेचनकं ध्यायं निरन्तरं मृगेन्द्रवाहे कालेन मृडस्त्वन्मुखतां गतः। कार्तिकी चन्द्रवदना कालिन्दी वीचिदोर्लता अरुणाम्भोजचरणा जयति त्रिरुचिः शिवा। यत्ते गजपरः कालो यद्बाहुर्लोकरक्षकः युक्तं द्वयं शिवे मध्यः त्वन्सन्नाको न नाकराट्। स्वदेहदेव या देवी प्रदीपादेवदीपिका आविर्बभूव देवानां स्तुवतां हर्तुमापदः। धैर्यचातुर्यगाम्भीर्य वीर्यसौन्दर्यशालिनी रत्नं नितम्बिनी जातौ मे निरेयां सुरासुराः। यदीयहं कृत्यनले धूम्राक्षो भवदाहुतिः समाप्तिं भीषणं यावन्नैवाप विकत्थनं। चामुण्डा शिवदूत्यौ यत्कले दारुणविक्रमे भक्षयामासतुर्मूर्तिः केतिभिः सह रक्षसां। यस्याशूले जगमास्तं यशशम्भुनिशुम्भयोः नमामि विमलश्लोकां कौशिकीं नाम तां मुमां। यशोदागर्भजा जननात् यशोदां गोकुलस्य तां वन्दे भगवतीं नन्दां विन्ध्याचलनिवासिनीम्। अम्बिकामुपतिष्ठन्ताम् एता चण्डी मनुष्टुभः प्रसन्ना साध्वलङ्कारः सिद्धपद्मेक्षणा इव। श्रीभगवान् महर्षि रमणान्ते वासिनो वासिष्ठस्य नरसिंहसूनोः गणपतेः कृता उमासहस्रे अष्टमस्तबकः।